संकष्टनाशन श्रीविष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न संकष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न संकष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न संकष्टैः
पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः।
नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच
पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं
दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः
भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे
विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे शतल्पे शयानार्कचन्द्र द्विनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। इति श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कष्टनाशनविष्णुस्तोत्रं सम्पूर्णम्।